2016 सम्भाषणसन्देशः फेब्रवरी मासस्य कथा महासाहसी विधिचन्दः कथाकारः इन्दुशेखरः गुरुः हरिगोविन्दः पञ्जाबसिन्धादिप्रदेशान् यदा रक्षति स्म तदा प्रवृत्ता घटना एषा। ताराचन्दवक्तमलनामानौ हरिगोविन्दशिष्यौ गुरवे उभौ अश्वौ उपायनीकर्तुं स्वस्थानात् प्रस्थितवन्तौ। किन्तु मध्ये मार्गं यवनराजः शाहजहानः अश्वौ वशीकृत्य तौ ताडयित्वा प्रेषितवान्। तौ हरिगोविन्दसमीपम् आगत्य प्रवृत्तं सर्वे निवेदितवन्तौ। तदवसरे विधिचन्दः पार्श्वे एव आसीत्। गुरोः खेदं दृष्ट्वा सः उक्तवान्, तौ अश्वौ अहम् आनेष्यामि इति। विधिचन्दः शूरः उपायचतुरः च। सः उत्तमानां तृणानां राशिं शिरसि वहन् शाहजहानशिबिरस्य मन्दुरासमीपम् अगच्छत्। अश्वाध्यक्षः सन्तोषेण तानि तृणानि क्रीतवान्। सप्ताहं यावत् एवमेव तृणानि विक्रीणानः विधिचन्दः अश्वाध्यक्षस्य मैत्रीं सम्पादितवान्। ततः सः मन्दुरायां नियुक्तः अभवत्। सर्वैः सह प्रीत्या व्यवहरन् श्रद्धया कार्यं कुर्वन् सः अचिरात् एव अश्वयोः सेवायां नियुक्तः अभवत्। मासद्वयाभ्यन्तरे उत्तमसेवया सः तयोः अश्वयोः प्रियः जातः। एकस्यां रात्रौ यदा सर्वे मदिरान्मत्ताः आसन् तदा विधिचन्दः एकम् अश्वं बन्धनात् विमोच्य तम् आरुह्य उत्प्लवनेन दुर्गभित्तिम् अतिक्रम्य रावीनद्यां पतित्वा तां तीर्त्वा निर्गत्य अनन्तरदिने गुरोः हरिगोविन्दवर्यस्य पुरतः प्रत्यक्षः अभवत्। अश्वस्य चौर्यस्य वार्तां श्रुत्वा शाहजहानः नितरां खिन्नः आश्चर्यचकितः च। केन जनेन केन उपायेन अश्वः अपहृत्य नीतिः इति तु केनापि न ज्ञातम्। विधिचन्देन अपरः अश्वः अपि आनेतव्यः अस्ति ननु? तदर्थं सः उद्यतः अभवत्। एतदवसरे सः ज्योतिषिकवेषेण शाहजहानस्य शिबिरं गतवान्। तस्य वचनचातुरीं दृष्ट्वा शाहजहानः अवदत् यत् अश्वः केन चोरितः, कथं चोरितः च इति भवान् वदेत् चेत् भवते विशेषपारितोषिकं दास्यामि इति। तत्र कः क्लेशः? यत्र अश्वः आसीत् तत् स्थलं प्रति भवन्तः मां नयन्तु तावत्। सर्वं परिशील्य अहं क्षणाभ्यन्तरे विदिष्यामि इति अवदत् विधिचन्दः। राजा सः अश्वशालां गतवान्। परीक्षाव्याजेन इतस्ततः सञ्चरन् तत्र विद्यमानस्य अश्वस्य उपरि हस्तं स्थापयित्वा स्वस्य अभिज्ञानं ज्ञापितवान्। सः अश्वः तम् अभिज्ञाय हर्षेण हेषारवन् अकरोत्। तस्य बन्धनम् उन्मोच्य क्षणाभ्यन्तरे तदुपरि उपविश्य विधिचन्दः शाहजहानम् उद्दिश्य, महाराज, सः अश्वः तेन एव क्रमेण अपहृतः येन क्रमेण अयम् अश्वः इदानीं दुर्गात् निर्गच्छेत्। चोरः तु विधिचन्दः यश्च अहमेव अस्मि। उभौ अपि अश्वौ गुरवे हरिगोविन्दवर्याय उपायनीकृतौ आस्ताम्। एतावता एकः स्वस्थानं प्राप्तः अस्ति। इदानीम् अयमपि तदेव स्थानं प्राप्स्यति इति उक्त्वा उत्प्लवनेन दुर्गभित्तिम् अतिक्रम्य रावीनद्यां कूर्दित्वा लीलया ताम् अतिक्रम्य ततः अदृश्यः अभवत्। विधिचन्दस्य साहसप्रवृत्तिं दृष्ट्वा शाहजहानः अन्ये अधिकारिणः महत् आश्चर्यम् अनुभूतवन्तः। कथा समाप्ता।